दशकं 97 त्रैगुण्याद् भिन्नरूपं भवति हि भुवने हीनमध्योत्तमं यद् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहारभेदाः त्वत्क्षेत्रत्वन्निषेवादितु यदिह पुनः त्वत्परं तत्तु सर्वं प्राहुर्नैगुण्यनिष्ठं तदनु भजनतो मंक्षुसिद्धो भवेयम् त्वय्येव न्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वद्भक्ते सेव्यमानान् अपि चरितचरान् आश्रयन् पुण्यदेशान् दस्यो विप्रे मृगादिषु अपि च सममतिः मुच्यमानावमानस्पर्धासूयादिदोषः सततमखिल भूतेषु सम्पूजये त्वां त्वद्भावो यावदेषु स्फुरति न विशदं तावदेवं ह्युपास्तिं कुर्वन्नैकात्म्यबोधे झटिति विकसते त्वन्मयोऽहं चरेयं त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञं तञ्चैनं भक्तियोगं दृढयितुमयि मे साध्यम् आरोग्यमायुः दिष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजायेव दुग्धं मार्कण्डेयो हि पूर्वं गणकनिगदित द्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वां तव भटनिवहैः द्रावयामास मृत्युं मार्कण्डेयश्चिरायुः स खलु पुनरपि त्वत्पर पुष्पभद्रातीरे निन्ये तपस्यन् अतुलसुखरतिः षट्तु मन्वन्तराणि देवेन्द्रसप्तमस्तं सुरयुवतिमरुन्मन्मथैर्मोहयिष्यन् योगोष्मप्लुष्यमाणैः न तु पुनरशकत् त्वज्जनं निर्जयेत् कः प्रीत्या नारायणाख्यः त्वमथ नरसकः प्राप्तवानस्य पार्श्वं तुष्ट्या तोष्टूयमानः स तु विविधवरैः लोभितो नानुमेने द्रष्टुं मायां त्वदीयां किल पुनरनवृणोत् भक्तितृप्तान्तरात्मा माया दुःखानभिज्ञः तदपि मृगयते नूनमाश्चर्यहेतोः याते त्वय्याशु वाताकुलजलदगलत्तोयपूर्णातिगूर्णत् सप्तार्णो राशिमग्ने जगति सतुजले सम्भ्रमन् वर्षकोटिः दीनप्रेक्षिष्टदूरे वटदलशयनं कञ्चिदाश्चर्यबालं त्वामेव श्यामलाङ्गं वदनसरसिजन्यस्तपादाङ्गुलीकं दृष्ट्वा त्वां हृष्टरोमा त्वरितमभिगतः स्पृष्टुकामो मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलं दृष्टवान् विष्टपौघं भूयोऽपि श्वासवातैः बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैः मोदादाश्लेष्टुकामः त्वयि पिहिततनौ स्वाश्रमे प्राग्वदासीत् गौर्या सार्धं तदग्रे पुरभिदतगतः त्वत्प्रियप्रेक्षणार्थे सिद्धानेवास्य दत्त्वा स्वयमयम् अझरा मृत्युतादीन् गतोऽभूत् एवं त्वत्सेवयैव स्मररिपुरपि स प्रीयते येन तस्मात् मूर्तित्रयात्मकस्त्वं ननु सकलनियन्तेति सुव्यक्तमासीत् त्रंशेऽस्मिन् सत्यलोके विधिहरिपुरभित् मन्दिराणि ऊर्ध्वमूर्ध्वं तेभ्योऽप्यूर्ध्वं तु माया विकृतिविरहितो भाति वैकुण्ठलोकः तत्र त्वं कारणाम्बस्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्माद्वयात्मा पवनपुरपते पाहि मां सर्वरोगात्
करारविन्देन पदारविन्दं मुखारविन्देन विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानं पालं मुकुन्दं मनसा स्मरामि। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।